सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्य मान्या वीन्द्राद्रिमुग्र्य गणेशाभिधामे विदग्धां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्दं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्य हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महाचित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा सन्निधानं गता मानवा मे भवाम्बोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यदाब्देस्तरङ्गालयं यान्ति तुङ्ग तदैव पदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासे नराये अधिरूढा तदा पर्वते राजते ते अधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्बोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्चन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणद्धं सखे मञ्जुले अत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानाम् क्वणत्किङ्किणीमेखलाशोभमानां लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमानाम् पुलिं देशकन्या घना भोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते वसुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणसौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदाः षण्मृगाङ्कायदि स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात् सदा पूर्णबिम्बः कलङ्कैश्च हीनस्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चत्कटाक्षावलिभृङ्ग सङ्गोज्ज्वलानि सुदास्यन्दिबिम्बाधराणि ससूनो तवालोकये षण्मुखाम्बोरुहाणि
विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यं दिशु द्वादशवीक्षणेषु मयि षट्कटाक्षः सकृत्पातितस्य भवेत्तद्दयाशीलकानामहानिः सुताङ्गोद्भवो मे असि जीवेति श्रद्धा जपन्मन्त्रमीशो मुदा जिघ्रते यन् जगद्भारभृद्भ्यो जगन्नाथतेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिराम चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासाः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायापि वर्षेति हस्तान् प्रसार्य वयत्यादरात् शङ्करे मातुरं कात् समुत्पत्यतातं श्रयं तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम् कुमारे सूनु गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारिवक्त्रे भयोत्कम्पिगात्रे प्रयाणोन्मुखे मय्यनादे तदानीं द्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपादहच्छिन्दिबिन्दितिमां तर्जयत्सु मयूरं समारुह्य माभैरिति त्वं पुरः शक्तिपाणिर्ममायाहि शीघ्रम् प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थये अनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया सूरनामा हतस्तारकः सिंहवक्त्रश्च दैत्यः ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवां दीनबन्धुस्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लप्तबाधं ममादिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगामहन्तः पिशाचाच्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात् तारकारे द्रवन्ते दृशि स्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तेर्मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावाः मुनीनामुताहो नृणां भक्तिभाजामभीष्टप्रदाः सन्ति सर्वत्र देवाः नृणामं त्यजानामपि स्वार्धदाने गुहद्देवमन्यं न जाने कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वा धनारी गृहे ये मदीयाः यजन्तो नमन्तः स्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारा मृगाः पक्षिणो दंशकाये च दुष्टा तदा व्याधयो बाधकाये मदङ्गे भवच्छक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैला
जनित्री पिता च स्वपुत्रापराधम् सहेतेन किं देवसेनाधिनाथ अहं चाति बालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदाने ससूनो भुजङ्गाख्यवृत्तेन क्लप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायुर्लभेत् स्कन्दसायुज्यमन्ते नरः सः। ఇది శ్రీమద్ పరమహంస పరివ్రాజకాచార్యస్య శ్రీ గోవింద భగవత్ పూజ్య పాద శిష్యస్య శ్రీమద్ శంకర భగవతః కృతౌ శ్రీ సుబ్రహ్మణ్య భుజంగం।